भक्ताः पुरतः विराजमानाः संस्कृतबान्धवाः। वयं जानीमः संस्कृतं सुरभाषा देवभाषा अस्मदीया भाषा। भाषाणां मातृभाषाणां मातृभाषा इति वयं जानीमः। पुरा भाषिता भाषा अपि आसीत् सर्वैः। साम्प्रतं केचन एव वार्तां कुर्वन्ति। संस्कृतभारत्याः लक्ष्यं वर्तते संस्कृतं सर्वेषां, संस्कृतं सर्वत्र, संस्कृतं सर्वव्यापी, संस्कृतं सर्वस्पर्शी इति। एतदेव मनसि निधाय संस्कृतान्दोलनं कुर्वन्तः स्मः वयं 40 वर्षेभ्यः। अत्र विशेषतया युवानः अपि बहवः सन्ति। इदानीं तु अद्यतन युवानः स्वस्थनपौराः भवन्ति, अतः तेषामेव अधिकं दायित्वं वर्तते। अनन्तरम् अस्माभिः एतावत्पर्यन्तं बहुविध उपकरणानां साहाय्येन बहुविधकार्याणि कृतानि। अग्रे इतोपि कार्यमपि साधनीयं वर्तते। अतः कीदृशानि कार्याणि साधनीयानि इति किञ्चित् चिन्तयामः 5 निमेषेषु। वयं जानीमः एतत्तु महाराज्यं। महाराज्ये अत्यन्त प्रमुखाः अत्र आसन् वर्तन्ते भविष्यन्ति च। विशेषतया आध्यात्मिकप्रमुखाः स्वामिनः इत्यादयः महान्ताः वर्तन्ते। एतत्तु अत्यन्तभक्तिभूमि मोक्षभूमि च। एवमेव समराङ्गणे अपि युद्धभूमि च। अत्यन्तयोद्धारः अत्र वर्तन्ते। साक्षात् अत्र अस्मिन् भूमौ अस्यां भूमौ अत्र वीरसावर्करः, बालगङ्गाधरतिलकः, डॉक्टर दीनबन्धु इत्यादयः बहवः, पाण्डुरङ्ग अठावले इत्यादयः बहवः सन्ति। एवमेव गुरवः अपि बहवः सन्ति। एतादृशपुण्यभूमौ प्राप्तजन्मानः वयम् अस्माकं कार्यविषये किञ्चित् समीचीनतया चिन्तयामः। कारणम् अस्माकमपि लक्ष्यं भवेत् इति। तत्र ज्येष्ठाः वदन्ति क्षणशः कणशः चैव विद्याम् अर्थं च साधयेत्, क्षणत्यागे कुतो विद्या कणत्यागे कुतो धनम्। अतः प्रतिक्षणमपि विद्यार्थिदशायाम् अनन्तरं च योजयित्वा अस्माभिः विद्यार्जनं करणीयम्। प्रतिकणमपि यौवने योजयित्वा धर्ममार्गेण धनं सम्पादनीयम्। सम्पादितधने कञ्चित् भागं वयम् अवश्यं दानधर्मादिकार्यक्रमान् कर्तुं विनियोगमपि कुर्मः। तेनैव अस्माकं पुण्यं भवति। यदा यदा वयं जन्म प्राप्तवन्तः इति तथ्यं तथैव मरणमपि ध्रुवमेव इति वयं जानीमः। अस्माकं गमनसमये वयं सूचीमपि वयं न स्वीकृत्य गच्छेम। केवलं द्वयमेव अस्माकं पृष्ठतः आगच्छति, कृतं पुण्यं कृतं पापं। कृतं पुण्यं वस्तुतः बैंक अकौण्ट् बैलेन्स् इति वदामः। कृतं पापं तद् नेगेटिव् एनर्जि, तदपि वयं नयामः। यदा वयं नेगेटिव् एनर्जि वयामः, पापमपि नयेम, अग्रिमजन्मनि तस्य परिणामः भिन्नः भवति। तत्सर्वम् अस्माभिः एव पालनीयं, पुनः अस्माभिरेव आचरणीयं भवति। यदि पुण्यमेव वयम् आचरामः तर्हि अग्रिमजन्मनि सम्यक् अपि भवति। एकदा एकः साधुः, एकः बालकः, द्वौ एकस्मिन्नेव याने मिलित्वा प्रयाणं कृतः। तत्र बालकः साधुमहात्मानं पृष्टवान्, महात्मा भगवान् सहभागं कर्तुं कथं न जानाति, एवं पार्शियालिटी किमर्थं दर्शयति, भेदं दर्शयति जने जने किमर्थम् इति पृच्छति। वत्स, भवान् कुत्र भेदं दृष्टवान् वदतु इति पृच्छति गुरुः। तथा शिष्यः वदति, पश्यतु, अहं तु बालः अस्मि, किन्तु कार्यानेन गच्छामि। मया सह शुनकः अपि अस्ति। एतं पश्यतु, शुनकः अत्यन्तवैभवोपेतने तस्य जीवनमपि अस्ति, यथा मम जीवनं। किन्तु पुरतः एकः बालः अस्ति, सः अवकरकण्डोले स्थितम् अवकरं सर्वमपि निष्कास्य तस्मात् भोजनम् अन्विष्य खादति। किमर्थं भेदं दर्शयति? मम कृते कृपां कृतवान्, तस्य कृते कृपां न कृतवान्, किमर्थम् इति
इति मम प्रथमः प्रश्नः। द्वितीयः प्रश्नः वर्तते, पश्यतु, मम कुक्कुराय वयं 10,000 परिमितं धनं व्ययं कुर्मः, तत्र कुक्कुरः वर्तते, उच्छिष्टं सर्वमपि खादति, किमर्थं भेदः इति। तर्हि तदा महात्मा वदति, भगवान् सर्वान् समानरूपेण एव पश्यति, भेदं न जनयति, किन्तु मानवः तस्य उपयोगकरणे दुरुपयोगं करोति, सदुपयोगं न करोति, समयस्य व्यर्थमपि करोति इति कारणेन यत् कुर्यात् तद् न करोति, यत् न कुर्यात् तदेव करोति इति कारणेन यदि कुकार्यं करोति अग्रिमजन्मनि तस्य पुनः अधःपातालं भवति तस्य जन्मनि। वयं जानीमः जन्मानि कति सन्ति इत्युक्ते 84,00,000 वर्तन्ते। वयं विश्वासं कुर्मो वा न कुर्मो वा तावन्ति जन्मानि तु सन्ति एव, तावन्ति लिविङ्ग् थिङ्ग्स् जीवाः वर्तन्ते तथा। किन्तु तत्र 21,00,000 परिमितं जलोद्भवाः, 21,00,000 परिमितं फङ्गस् इत्यादि उद्भवाः, 21,00,000 पशुपक्ष्यादिनः कीटकादिकं, 21,00,000 मानवाः, किंपुरुषाः, किन्नाः, यक्षराः इत्यादयः वर्तन्ते इति वयं जानीमः। यदा वयं पुण्यम् आचरामः तर्हि वयम् उत्तमजन्म प्राप्नुमः, यदि पापम् आचरामः तर्हि अस्माकं जन्मनः अवनतेः कारणं भवति, तेन वयम् अधोजन्मानि अपि प्राप्नुमः इति